नमस्ते। सिम्पल फिल्टर विथ लिनक्स इत्याख्यपाठे सर्वेषां स्वागतम्। अत्र एतान् अंशान् ज्ञास्यामः। हेड, टेल, सोर्ट्, कट एण्ड पेस्ट। एते आदेशाः कमाण्ड लाइन् इत्यत्र अक्षरसमूहानां विपरिणमनाय उपयुज्यन्ते। टर्मिनल इत्यत्र इति चिह्नम् अस्ति चेत् आदेशनिर्वहणाय भवान् मूलोपयोक्ता भवेत्। सुदो सु अथवा सु रूट। फलके इति चिह्नम् अस्ति चेत् आदेशनिर्वहणाय सामान्योपयोक्ता भवति चेत् अलम्। यत्र च सञ्चिकाः रक्षिताः भवन्ति तत्र भवन्तः पाथ इत्यस्य परिवर्तनेन विना औत्सर्गिकसंस्थापनं मात्रं कृतवन्तः इति अहं चिन्तयामि। अहं लिनक्स तन्त्रांशम् उपयुञ्जामि। माउस, कीबोर्ड अपि च विंडो मध्ये मैक्सिमाइज़ मिनिमाइज़ इत्येतेषां पूर्वज्ञानं वर्गाय अनिवार्यमस्ति। उत्सर्गेण सञ्चिकायाः प्रथमपङ्क्तिप्रदर्शनार्थं ASCII फाइल इति नाम्ना अनुसृतं हेड इति आदेशम् उपयुञ्ज्महे। अधुना सञ्चिकां सृजामः। अथ गच्छन्तु एप्लिकेशन्स्, एक्सेसरीज़, टेक्स्ट् एडिटर। समयाभावात् अहम् एतावता एव इमां सङ्ख्याम् अपरसञ्चिकायाम् उद्घाटितवान् अस्मि। अधुना कॉपी कृत्वा पेस्ट् करोमि। फाइल नुत्त्वा सवे नुदन्तु। numbers.txt इति सञ्चिकानाम दत्त्वा सवे इति नुदन्तु। सञ्चिकां पिदधतु। अथ गच्छन्तु एप्लिकेशन्स्, एक्सेसरीज़, टर्मिनल। अधुना सृष्टसञ्चिका दृश्यते उत न इति पश्यामः। एलएस इति टङ्कयित्वा enter नुदन्तु। एतेन गृहसन्धारिकायां विद्यमानानां सर्वासां धारिकानां सञ्चिकानां च सूचीं निर्मितवन्तः। सृष्टसञ्चिकास्थविषयान् पठितुं कैट् इति आदेशम् उपयुञ्ज्महे। कैट् num सञ्चिकानाम्नः स्वयंपूरणाय tab नुदन्तु, enter नुदन्तु। एवमेव हेड इति आदेशे अपि कुर्मः। हेड numbers.txt इति टङ्कयित्वा enter नुदन्तु। अधुना प्रथमदशपङ्क्तयः दर्शिताः। प्रथमपञ्चपङ्क्तीः द्रष्टुं -n5 इति विकल्पं हेड इति आदेशस्य सञ्चिकानाम्नः च मध्ये उपयुज्यताम्। अप कीलं नुत्त्वा मध्ये आगत्य -n5 इति टङ्कयित्वा enter नुदन्तु। अधुना केवलं प्रथमपञ्चपङ्क्तयः दृष्टाः अभवन्। अधुना प्रेजेन्टेशन् प्रति गच्छामः। टेल इति आदेशः हेड इति आदेशस्य विरुद्धतया प्रवर्तते। एषः उत्सर्गेण सञ्चिकायाः अन्तिमदशपङ्क्तीः दर्शयति। टर्मिनल प्रति गन्तुम् अहम् Alt अपि च Tab इति नुदामि। टेल numbers.txt केवलम् अन्तिमपञ्चपङ्क्तीः द्रष्टुं टेल आदेशस्य सञ्चिकानाम्नः च मध्ये -n5 इति विकल्पः उपयोक्तव्यः। -n5 इति विलिख्य enter नुदन्तु। स्लाइड्स् प्रति गच्छन्तु। उपकरणे घटितवृत्तं लॉग इति सञ्चिकायां भवति। उपयोक्तॄणां निर्गमनप्रवेशयोः विवरणं auth.log इति सञ्चिका निर्वहति। -s इति विकल्पप्रयोगेन इतिवृत्तसञ्चिकानाम् अन्तज्ञानमेव टेल इति आदेशस्य प्रमुख उपयोगः। इतिवृत्तसञ्चिकायां नूतनपङ्क्तिः युक्ता भवति चेत् टेल आदेशः उत्सर्गेण तां पङ्क्तिम् अन्तिमत्वेन स्वीकृत्य ततः पूर्वतनदशपङ्क्तीः दर्शयति। टर्मिनल प्रति गच्छन्तु। टेल -f /var log auth.log। अधुना पटलाकृतिं न्यूनं करोमि। अधुना अपरं टर्मिनल उद्घाटयाम। एप्लिकेशन, एक्सेसरीज़, टर्मिनल। अधुना पटलाकृतिं न्यूनं करोमि। येन च टेल इति आदेशः कथम् इतिवृत्तसञ्चिकायाम् अन्तिमपङ्क्तिम् अनुसरति इति एकपटले एव प्रदर्शयितुं शक्नोमि। सु रूपेण स्वोपयोक्तृनाम दत्त्वा enter नुदन्तु। कञ्चित् दुष्टं कूटशब्दं विलिख्य enter नुदन्तु।
टेल इति यत्र कार्यं करोति तत्र काचित् नूतना पङ्क्तिः युक्ता वर्तते इति द्रष्टुं शक्नुवन्ति। दिनाङ्कसमयौ दृढीकरणवैफल्यं कदा जातमिति सूचयन्ति। उपकरणस्य दिनाङ्कसमयनिश्चयार्थं दते इति टङ्कयित्वा enter नुदन्तु। टर्मिनल पिधातुं exit इति टङ्कयन्तु। प्रचलितं टेल इति आदेशं पिधातुं Ctrl C नुदन्तु, अपि च पटलं बृहत् कुर्वन्तु। वयं पूर्वोदाहरणे केवलं auth.log फिले इति दृष्टवन्तः। एताः लिनक्स मध्ये सामान्यतः उपयोग्याः इतिवृत्तसञ्चिकाः। लिनक्स उपकरणप्रशासकः इमाः इतिवृत्तसञ्चिकाः वीक्षते, येन च सः यन्त्रे समस्यानिवारणार्थं विवरणं प्राप्नुयात्। सोर्ट् इति आदेशः अन्वर्थरूपेण आरोहणावरोहणक्रमयोः वा सञ्चिकास्थविषयान् व्यवस्थापयति। सोर्ट् नंबर्स्.टीएक्सटी इति आदेशः number.txt इति सञ्चिकाम् आरोहणक्रमेण वर्गीकरोति। अत्र किञ्चित् विचित्रमवधेयं भवद्भिः। सोर्ट् इति आदेशः केवलं प्रथमाक्षरं पश्यति, अतः 10, 11, 12 इति सङ्ख्याः 2 इति सङ्ख्यायाः प्राक् दृश्यन्ते। तन्निवारणाय -n इति विकल्पं योजयन्तु। -n इति विलिख्य enter नुदन्तु। अधुना सोर्ट् आदेशः सम्पूर्णां सङ्ख्यां पश्यति। number.txt इत्येतं व्युत्क्रमेण वर्गीकर्तुं -r इति विकल्पं योजयन्तु। अत्र काश्चन सङ्ख्याः पुनरावृत्ताः सन्ति इति द्रष्टुं शक्नुमः। तन्निवारणाय -u इति विकल्पं योजयन्तु। टर्मिनल प्रति गच्छन्तु। अप् कीलं नुदन्तु। u इति विलिख्य enter नुदन्तु। पूर्वं वारद्वयं 2 इति प्रदृष्टमासीत्, अधुना तु एकवारमेव प्रदृष्टमस्ति। अधुना स्तम्भाधारेण सञ्चिकाव्यवस्थापनं कथमिति पश्यामः। अधुना अधोनिर्दिष्टमनुसृत्य सञ्चिकां सृजामः। गच्छन्तु एप्लिकेशन्स्, एक्सेसरीज़, टेक्स्ट् एडिटर। समयरक्षणाय एतावता एव अन्यसञ्चिकायां विद्यमानं दत्तांशं कॉपी कृत्वा पेस्ट् करोमि। Ctrl C, Ctrl V। फिले इति नुत्वा इदं marks.txt नाम्ना रक्षामः। सवे इति नुदन्तु। अत्रस्थाङ्कानां विषये अवधानस्य आवश्यकता नास्ति। इमां सञ्चिकां पिदधातु। marks.txt इति सञ्चिकां द्वितीयस्तम्भस्य आधारेण व्यवस्थापयामः। टर्मिनल प्रति गच्छन्तु। सोर्ट् स्पेस् marks.txt स्पेस् -t स्पेस् ओपन इन्वर्टेड् कमास् स्पेस् क्लोज़ इन्वर्टेड् कमास् स्पेस्। अत्र -t इति सीमानिर्धारणार्थमस्ति। उद्धरणचिह्नयोर्मध्यस्थरिक्तस्थानं तत् प्रतिनिधीकरोति। -k2 इति द्वितीयस्तम्भनिमित्तम् अस्ति, यत्र च सोर्ट् भवेत्। enter नुदन्तु। cat marks.txt। यदा द्वितीयस्तम्भस्य आधारेण सोर्ट् कुर्मः, तदा यदि अवैर् इति बाला इत्यस्मात् उपरि आगच्छति, तर्हि एषा मूलसञ्चिका अस्ति इति ज्ञातुं शक्नुमः। कट् इति आदेशः सञ्चिकायां निर्दिष्टसूचनाः कर्तयितुम् उपयुज्यते। अथ marks.txt इत्यस्मात् कतिचन नामानि कर्तयामः। अधुना टर्मिनल प्रति गच्छामः। Alt Tab। कट् स्पेस् marks.txt स्पेस् -d स्पेस् ओपन इन्वर्टेड् कमास् स्पेस् क्लोज़ इन्वर्टेड् कमास्
स्पेस्। अत्र कट् इति आदेशे D इति सीमां निर्धारयति, अपि च उद्धरणचिह्नयोर्मध्यस्थरिक्तस्थानं नियामकं प्रतिनिधीकरोति। -F2 इति द्वितीयस्तम्भाय अस्ति। Enter नुदन्तु। पेस्ट् इति आदेशः अनेकसञ्चिकायाः पङ्क्तीः एकस्यां सञ्चिकायां विलयनं करोति। अधुना number.txt marks.txt इति सञ्चिकयोः उपयोगं कुर्मः। टर्मिनल प्रति गच्छन्तु। paste numbers.txt marks.txt इति विलिख्य enter नुदन्तु। अधुना marks.txt इत्यस्य प्रथमपङ्क्तिः number.txt इत्यस्य प्रथमपङ्क्तौ युक्तम् अभवत्। एतत् फलितं कान्काट फिले इति नामकसञ्चिकां प्रति विचालयितुं रिडायरेक्ट् कुञ्चिका उपयुज्यते। टर्मिनल प्रति गच्छन्तु। उप् इति कीलं नुदन्तु। रिडायरेक्ट् अर्थात् ग्रेटर थान् चिह्नं कान्काटफाइल.txt इति च टङ्कयित्वा enter नुदन्तु। कैट् कान्काटफाइल.txt। अधुना स्लाइड्स् प्रति गच्छामः। क्रमशः नियमितानां सङ्ख्यानां निर्माणं पेस्ट् द्वारा यदि मुद्रापयितुम् इच्छामः तर्हि -s इति उपयोक्तुं शक्नुमः। paste -s numbers.txt। स्लाइड्स् प्रति गच्छन्तु। स्पोकेन ट्यूटोरियल् इत्येतत् तल्क् तो a टीचर इति प्रकल्पस्य भागः अस्ति, यच्च नेशनल मिशन ओन् एजुकेशन थ्रौघ ICT MHRD भारतसर्वकारेण साहाय्यीकृतः अस्ति। अधिकविवरणं जालपुटेऽस्मिन् उपलभ्यते। अस्याः लेखनप्रतेः अनुवादकर्त्री संस्कृतभारती अस्ति। अस्य प्रवाचकः देहलीतः वासुदेवः आपृच्छति।